ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमानुसारं 15 पाठः गतपाठः सम्पन्नः, क्षन्तव्यः 14 पाठः गतपाठः सम्पन्नः। तस्मिन् हि 14 पाठे अस्माभिः तत्र नपदान्तदुर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरविधिषु इति सूत्रमादाय तत्र विचारः कृतः। तत्रापि विशिष्य सवर्णविधौ यद् उदाहरणं स्वीकृतं वर्तते ग्रन्थकारेण शिण्ढी इति, तस्य उदाहरणस्य सङ्गतिः भवति वा न वा इति तत्र चर्चा कृता वर्तते। तत्र उक्तं यत् श्नमकारस्य लोपः अत्र अजादेशः, नाम वस्तुतः सवर्णविधौ इदम् उदाहरणं न भवति इत्युक्त्वा उक्तं श्नमकारस्य लोपः अत्र अजादेशः भवति, तत्स्थानीभूतः श्नमकारः एव। तस्मिन् सति नकारस्य अनुस्वारप्रसक्तिरेव नास्ति। तथा च अनुस्वारस्य स्थानीभूतात् अचः पूर्वत्वेन कदापि अदृष्टत्वात् तस्य परसवर्णे कर्तव्ये अचः परस्मिन् इत्यल्लोपस्य स्थानिवत्वं न प्रसक्तम्, अतः तस्य निषेधः अपि व्यर्थः इत्युक्तम्। परन्तु तत्र तत्त्वबोधिनीकारस्य किञ्चन मतं वर्तते। तत्त्वबोधिनी व्याख्या च प्रौढमनोरमा व्याख्यानम् अनुसरति इति वयं जानीमः। प्रौढमनोरमा व्याख्या तु स्वयं दीक्षितेन कृता व्याख्या वर्तते तत्र सिद्धान्तकौमुद्याः। तत्र शिण्ढी इति रूपमेव प्रस्तुतं। तत्र तत्त्वबोधिनीकारेणपि तत्र प्रौढमनोरमायाः अनुसरणं कुर्वता तत्र उक्तं यत् अत्र पूर्वत्वेन दृष्टस्य विधिः यः वर्तते तस्यापि स्थानी यः वर्तते, पूर्वत्वेन दृष्टस्य विधिः कः वर्तते? परसवर्णविधिः। स च परसवर्णः कस्य कर्तव्यः वर्तते? अनुस्वारस्य कर्तव्यः वर्तते। अतः पूर्वत्वेन यः विधिः दृष्टः वर्तते परसवर्णरूपः, तस्मादपि पूर्वं तस्य स्थानीरूपः यः वर्तते अनुस्वारः, तद्विधौ कर्तव्ये अपि तत्र पूर्वत्वं, नाम पूर्वत्वस्यापि अत्र नाम पूर्वत्वेन दृष्टस्य सवर्णविधेः स्थानिनः अपि अत्र पूर्वत्वं भवति इति तेन उक्त्वा तत्र समन्वयनं क्रियते। परन्तु प्रौढमनोरमायाः व्याख्याता शब्दरत्नकारस्तु एतन्नाङ्गीकरोति। सः तु कथयति यत् तितापयति इति प्रयोगे तर्हि अनिष्टता स्यात् यदि एवं सिद्धान्तं स्वीकुर्मः इति। तत्र का अनिष्टता स्यात्? तत्र उक्तम् अत्र अचोञ्यणिति इति वृद्ध्या लब्धस्य आकारस्य पुगागमे कर्तव्ये उकारलोपस्य स्थानिवद्भावे सति उकारेण व्यवधाने अणिपरकत्वाभावात् पुगागमः न स्यात्। पुगागमः यदि न स्यात् तर्हि तितापयति इति रूपं न स्यात्। एवं किल? तर्हि तत्र तितयति इति किमपि अनिष्टः प्रयोगः स्यात्। प्रयोगस्तु अपेक्षितः तितापयति इति। तर्हि इदम् उदाहरणमेव अत्र न स्वीकर्तव्यम्। अत्र तु सवर्णविधौ उदाहरणं पाद्धसति इति उदाहरणं स्वीकर्तव्यम् इति तत्र शब्दरत्नव्याख्याने उक्तं वर्तते।
एवं रीत्या केचन विचाराः अस्माभिः तत्र सवर्णविधौ शिण्ढी इति यद् उदाहरणं स्वीकृतं वर्तते तस्य उदाहरणस्य तत्र कश्चन प्रत्याख्यानपक्षः अपि दृष्टः। नाम वस्तुतः दीक्षितस्य खण्डनम् इत्येव तत्र वक्तव्यं, यतः प्रौढमनोरमा व्याख्याने तत्र शिण्ढी इति उदाहरणं स्वीकृतं वर्तते। तद् शिण्ढी इति उदाहरणं न युज्यते इति तस्य निषेधः अथवा तस्य दूषणं सिद्धान्तरत्नाकराख्यग्रन्थे अपि कृतं वर्तते, अपि च व्याख्याने अपि तत्र उक्तं वर्तते यद् अत्र तु पाद्धसति इति उदाहरणमेव स्वीकर्तव्यम् इति तत्र कश्चन विचारः अस्माभिः तत्र मूलातिरिक्तः विचारः, परन्तु मूलसम्बद्धः एव विचारः तत्र उद्ग्रन्थस्थः विचारः श्रुतः। तत्र च पाद्धसति इत्यत्र युक्त्यर्थम् अथवा एतस्य उदाहरणस्य सिद्ध्यर्थं तत्र अचः परस्मिन् इत्यस्य पूर्णतया अर्थस्य अवगमनाय अस्माभिः प्रकरणान्तरस्य इतोपि प्रतीक्षा कर्तव्या अस्ति। यथा भाष्ये तत्र क्वचित् पूर्वस्मादपि विधौ तत्र परस्य पूर्वस्मात् परस्य विधौ कर्तव्ये अपि क्वचित् स्थानिवद्भावः भवति इत्यपि अस्माभिः एकः भाष्योक्तः सिद्धान्तः अग्रे पठिष्यते। अतः एव तत्र पूर्णतया अस्य उदाहरणस्य समन्वयनम् अधुना न कृतं मया, यतः शब्दरत्नाख्यः विषयः अत्र आरब्धव्यः भवति इत्येकः विषयः। किञ्च अचः परस्मिन् पूर्वविधौ इत्यस्य सूत्रस्य अर्थकरणे पक्षान्तरमपि वर्तते भाष्ये चर्चितं, तस्य अर्थस्य विचारः च अग्रे भविष्यति। तद्वयम् अग्रे एव करिष्यामः। सद्यः अत्र तु इदम् उक्त्वा एव अस्माभिः त्यक्तं यत् पाद्धसति इति यद् उदाहरणं भवति तद् वस्तुतः सवर्णविधौ परनिमित्तः अजादेशः न स्थानिवत् इति निषेधस्य उदाहरणं तद्भवति। शिण्ढि इति तु साक्षात् न भवति। शिण्ढि इति तु तत्र अनुस्वारविधौ अन्तर्भाव्यः वस्तुतः सः प्रयोगः। एवं किल, यतः अनुस्वारविधिः आदौ तदनन्तरं तस्य परसवर्णत्वविधिः तत्र वक्तव्यः। अतः तत्सदृशम् एव उदाहरणम् अस्माभिः अनुस्वारविधौ दृष्टं। किं तद् शिंशन्ति इति, एवं किल। अतः शिंशन्ति इत्यत्र अस्माभिः दृष्टमेव, नाम नकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति, श्नसोरल्लोपः इति। तस्य स्थानिवद्भावः सः लोपः स्थानिवद्भावं न प्राप्नोति, नाम अभावं न प्राप्नोति, नाम अकारभावं न प्राप्नोति। अकारभावः यदि तत्र अकारभावः तेन यदि प्राप्येत तर्हि तु तत्र नकारस्य अनुस्वारः एव न स्यात्। नश्चापदान्तस्य झलि कुतः झलपरकत्वाभावात्। अतः अनुस्वारविधावपि तत्र परनिमित्तः अजादेशः न स्थानिवत् इति वक्तव्यं। केन? नपदान्तद्विर्वचनवरे यलोपस्वरसवर्णानुस्वार इत्यादिना सूत्रेण। तदनन्तरम् अस्माभिः दीर्घविद्धौ परनिमित्तस्य अजादेशस्य स्थानिवद्भावस्य निषेधः दृष्टः। तत्रोक्तम् उदाहरणं प्रतिदीवना इति। तत्र चोक्तम् अत्र दीर्घविधौ यथा प्रतिदीवना, तत्र तर्हि किमुक्तं? हलिचेति दकारात् इकारस्य दीर्घे कर्तव्ये अल्लोपो न स्थानिवत् इति। नाम मूलशब्दः अत्र प्रतिदीवन् इति। एवं किल, हलिच इत्यनेन दि इत्यत्र इकारस्य दीर्घः यदि कर्तव्यः तर्हि तस्य उपधात्वम् अपेक्षितं। कस्य? दिवि इति धातोः उपधात्वं तदैव लप्स्यते यदि तत्र हल्परकत्वं लप्स्यते। एवं खलु, हल्परकत्वं तदा लप्स्यते यदा अत्र दिवन् इत्यत्र वकारोत्तरवर्तीयः अकारः तस्य लोपः भविष्यति, तदा एव धातोः इकारः तत्र लप्स्यते उपधात्वेन, ततश्च तस्य दीर्घो भविष्यति। यदि अत्रापि लुप्तः अकारः स्थानिवद्भावं प्राप्नुयात्
तर्हि लोपः अकारवत् स्यात्। अकारवत् स्यात् यदि तर्हि हलिच इत्यस्य सूत्रस्य कृते हलपरकत्वं न लभ्येत। हल्परकत्वं यदि न लभ्येत तर्हि तत्र प्रतिदीव्ना इत्यत्र दीर्घोऽपि न स्यात्। अतः दीर्घविधौ तत्र स्थानिवद्भावस्य निषेधः स्यात् इति एतदर्थं तत्र न पदान्त इति सूत्रे दीर्घग्रहणं कृतम् इत्यर्थः भवतु। इदानीम् अग्रिमः विधिः कः इति पश्यामः चेत् तत्र सूत्रे जश् विधिः भवति। तस्य अद्य आरम्भः कर्तव्यः वर्तते। एतावांश्च विषयः अस्माभिः गतपाठे श्रुतः। एवञ्च अच्सन्धिप्रकरणस्य अयं 15 पाठः आरब्धः भवति। एवं किल 15 पाठे वयं जश् विधौ परनिमित्तः अजादेशः स्थानिवद् न भवति, यश्च प्राप्तः भवति, यच्च स्थानिवद्भावः अचः परस्मिन् पूर्वविधौ इत्यनेन प्राप्तः भवति, तस्य निषेधः इदानीं पठनीयः अस्ति। अस्तु, तदर्थं कथयति किं तत्र उदाहरणं किं जश् विधौ यथा सग्धिश्च मे इति। सग्धिश्च मे इति वेदस्य किञ्चन वचनं भवति। तत्रापि अस्माकं प्रयोजनम् अथवा अस्माकं यः विचारः अत्र प्रचलति सः विचारः अस्माभिः तत्र सग्धिशब्दविषयमादाय कर्तव्यः वर्तते। एवं वा न वा? अतः तत्र उदाहरणं स्वीकरिष्यते। न, उदाहरणं तु स्वीकृतं, सग्धिः तत्र क्रमः नाम धातुः स्वीकर्तव्यः वर्तते। तत्र अद्भक्षणे इति धातुः रूपं किं निर्मातव्यं? सग्धि इति। अद्भक्षणे इति किं कथयति अत्र पश्यन्तु, प्रक्रियां कथं कथयति, किमुक्तवान्? अद्भक्षणे क्तिन् बहुलं छन्दसि इति घस्लादेशः, घसिवसोर्हलिच इति इत्युपधः लोपः, झलो झलि इति सलोपः, झषस्तोर्धोधः इति तकारस्य धत्वं, झलाञ्झषि इति जष्ट्वेन घकारस्य गकारः, समानाग्धिः अदनं सग्धिः, समानस्य छन्दसि इति स्वभावः। एतावतीभिः पङ्क्तिभिः रूपसिद्धिः उक्ता वर्तते। परन्तु क्रमशः अहं वदामि, भवन्तः तत्र टिप्पणीपुस्तिकाम् अथवा बुद्धौ वा एतां समग्रां रूपस्थितिं स्थापयिष्यन्ति इति अहं भावयामि। यदि बुद्धौ स्थापयितुं कश्चन क्लेशः भवति तर्हि निश्चयेन टिप्पणीपुस्तिकायां रूपसिद्धिः लेखनीया, अन्यथा अवगमनं न भवति। आम्, अदधातुः समीचीनं। तदनन्तरम् अत्र सूत्रं भवति। अदधातोः आदौ तु क्तिन् प्रत्ययः कर्तव्यः, उक्तं खलु। अद् भक्षणे धातुः कः वर्तते? अद्भक्षणे इति धातुः। तस्मात् धातोः क्तिन् इति प्रत्ययः भवति। मूले अत्र यदि कौमा नास्ति तर्हि अर्धविरामं स्थापयन्तु, अद्भक्षणे इत्यस्मादनन्तरम्। अन्यथा अर्थः एवमपि गच्छेत्, नाम अद् भक्षणे क्तिन्, तथा न। अद्भक्षणे इति धातुः ततः क्तिन् इत्यर्थः। आम्, तर्हि अत्र बहुलं छन्दसि इति एकं सूत्रं वर्तते। तेन सूत्रेण अद् इत्यस्य स्थाने घस्ल् इति आदेशः भवति। लिदित् सः आदेशः, लि इत्यस्य संज्ञा भवति, घस् इत्येव अवशिष्यते। घस् क्तिन् इति स्थितिः भवति। क्तिनः कः अवशिष्यते? ति इत्येव अवशिष्यते। अतः घस् ति इति स्थितिः भवति।
समीचीनं। घसति इत्यवस्थायाम् अग्रे कथयति पश्यन्तु। घसि भसोर् हलिच इति एकं सूत्रं, तेन उपधालोपः नाम घस् इत्यत्र यः उपधा वर्तते अकारः तस्य लोपः भवति। एवं खलु घसि भसोर् हलिच, हल् परकत्वं तस्य कृते अपेक्षितं, क्तिनः त हल् अस्ति एव, एवं किल। अतः घस् इत्यत्र उपधालोपः कृतः। उपधालोपः नाम घकारोत्तरवर्ति यः अकारः वर्तते तस्य लोपः यदि कृतः तर्हि किम् अवशिष्टं? तर्हि तत्र घ स् नाम अकारः गतः, घ स ति इति स्थितिः लभ्यते। एवं खलु। घ स ति इत्यवस्थायाम् अग्रे कथयति झलो झलि इत्यनेन सकारस्य लोपः भवति। घस्लादेशः यः कृतः तस्य यः सकारः तस्य लोपः भवति। किम् अवशिष्यते? घ ति इत्येव अवशिष्यते। समीचीनं। तदनन्तरं घ ति इत्यवस्थायाम् अग्रे किं भवति चेत् तत् कथयति झषस्तथोर्ध्वोधः इति एकं सूत्रं। झषस्तथोर्ध्वोधः इत्यनेन सूत्रेण तत्र ति इत्यस्य तकारः अस्ति खलु, तस्य स्थाने धकारः भवति। का स्थितिः जायते? घधि ग्धि। का स्थितिः? ग्धि इति स्थितिः जायते। घधि इत्यवस्थायाम् अग्रे कथयति झलां झषि इत्यनेन सूत्रेण जष्त्वं क्रियते, नाम जष्ट्वेन अत्र घकारस्य स्थाने गकारः आगच्छति। किं रूपं सिद्ध्यति? गधि ग्धि इति, हलन्त ग अपि च ति मेलनेन ग्धि इति सिद्ध्यति। समीचीनं। ग्धिः इत्यस्य अस्माभिः सिद्धिः कृता। ग्धिः इत्यस्य कोऽर्थः? अदनम् अर्थात् अथवा भक्षणं। ग्धिः इत्यस्य अर्थः भक्षणम् इति वैदिकः अयं प्रयोगः। तदनन्तरम् अत्र बहुव्रीहि समासः क्रियते। तत्र विग्रहः उच्यते समाना नैव कर्मधारयः अपि भवितुम् अर्हति। कर्मधारयः एव। समाना च असौ ग्धिः च इत्यवस्थायां समासः प्रातिपदिकसंज्ञा सुब्लुक् समान ग्धि इति अवशिष्यते। पुंवद्भावादिकं कृत्वा समाना इत्यस्य समान इति भवति। समानग्धि इत्यवस्थायां तत्र तद् अत्र कर्मधारयः येन उच्यते सः तु पूर्वापर प्रथमचर्मजघन्ये समान मध्यमध्यमवीराश्च इत्यनेन समासः क्रियते। तदनन्तरं समान इति वर्तते खलु, तस्य स्थाने स इति आदेशः भवति। तदेव अग्रे व्याख्याता कथयन् अस्ति पश्यन्तु। समानस्य छन्दसीति स्वभावः केन सूत्रेण? अग्रे पठिष्यते अस्माभिः। समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इत्यनेन सूत्रेण सभावः क्रियते, नाम स इति आदेशः तस्य स्थाने क्रियते। अतः किमायाति? स ग्धि सग्धि, सुसस्य ऋत्वे विसर्गे सति सग्धिः इति रूपं सिद्धं भवति। समीचीनम्। अत्र यः विचारः तत्र दृष्टिम् इदानीं वयं करिष्यामः। तदर्थम् अग्रिमा पङ्क्तिः पठनीया। रूपसिद्धिः अस्माभिः ज्ञाता। अत्र उपधालोपः यत्र कृतः खलु तद्बुद्धौ स्थापयन्तु। उपधालोपः अत्र केन कृतः? घसि भसोर् हलिच इत्यनेन। कस्याम् अवस्थायां कृतः? घस् ति इत्यवस्थायाम् उपधालोपः कृतः आसीत् खलु। तदनन्तरं जष्ट्वं कृतम् आसीत्, एवं किल। तदनन्तरं घ ति इति खलु आसीत्। घ धि घकारस्य जष्ट्वेन गकारः खलु अस्माभिः आनीतः, अतः एव तत्र ग्धिः इति रूपं सिद्धम्। अतः तत्र उपधालोप वेलायाम् अवधानं कुर्वन्तु। तत्र आदेशः कः? लोपः। लोप इत्याख्यः आदेशः। समीचीनम्। तत्र कथयन् अस्ति अग्रे व्याख्याता अत्र जष्ट्वे कर्तव्ये, नाम घकारस्य जष्ट्वेन यः गकारः कृतः तस्मिन् जष्ट्वे कर्तव्ये उपधालोपो न स्थानिवत् इति। परनिमित्तः अजादेशः
उपधालोपः केन कृतः? घसिवसोर्हलि च। परतः क्तिनः हल् तत्र निमित्तरूपः भवति, अतः परनिमित्तः अजादेशः नाम क्तिन् इत्यत्र तकारं निमित्तीकृत्य अचः स्थाने यः आदेशः। कस्य अचः स्थाने कः आदेशः इति चेत् घस् इत्यत्र घकारोत्तरवर्ती अकारः वर्तते, तस्य अकारस्य स्थाने आदेशः। कः आदेशः? लोपादेशः। स्थानीवत् स्यात् नाम अचः परस्मिन् पूर्वविधौ इत्यस्य प्रवृत्तिं वदन्नस्मि अहं। स्थानीवत् स्यात् नाम अवत् स्यात्, पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। पूर्वत्वेन कः विधिः तत्र कर्तव्यः वर्तते इति चेत् सः पूर्वत्वेन क्रियमाणः विधिः वर्तते जष्ट्वविधिः। परन्तु यदि परनिमित्तः जादेशः स्थानिवत् अत्र जातः तर्हि तु जष्तुं न भविष्यति। कुतः? झलवर्णः यः वर्तते घ इति, ततः परतः झष् वर्णः न लप्स्यते। स च कः वर्तते? ध इत्यस्य धकारः। एवं खलु? झमै घढ धष् यः तत्र झषस्ततोर्धोधः इत्यनेन लब्धः वर्तते। नाम अकारेण व्यवधानं भविष्यति। झलां झषि इत्यस्य कृते झष्परकत्वम् अपेक्षितम् अस्ति। झष्परकत्वं यदि न लब्धं तर्हि अस्य घकारस्य गकारादेशः एव न भविष्यति। गकारादेशः न यदि स्यात् तर्हि तस्य तेन ग्धि इति रूपं न लप्स्यते। ग्धि इति न लप्स्यते तर्हि सग्धि इत्यपि न लप्स्यते। अतः अत्र परनिमित्तः अजादेशः यः वर्तते जष्ट्वविधौ कर्तव्ये तस्य निषेधः वक्तव्यः। केन? न पदान्तद्विरवचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजस् इत्यादिना सूत्रेण। एवं किल? अतः अत्र अव्यवस्था या आसीत् जायमाना स्थानिवद्भावेन सा तस्य स्थानिवद्भावस्य एव निवृत्तिः क्रियते, निषेधः क्रियते। तेन सग्धिः सग्धिश्च मे इति वैदिकः प्रयोगः सिद्धो भवति। एवं किल? इति जष्विधौ स्थानिवद्भावस्य निषेधस्य उदाहरणम्। इदानीं वयम् अग्रे नपदान्त इति सूत्रे अन्तिमः योऽयं विधिः उक्तः तस्य उदाहरणं द्रक्ष्यामः। उदाहरणं भवति कथयति न अन्तिमः विधिः कः? तत्र चर्विधिः वर्तते। चर्विधिषु च चर्विधिषु इति खलु उदाहरणं सूत्रं पठितमस्माभिः। न पदान्तद्विरवचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु। अतः चर्त्वविधावपि परनिमित्तः अजादेशः स्थानिवन्न भवति इति एतदर्थम् अस्माभिः अग्रे यद् उदाहरणमत्र दत्तं वर्तते तस्य प्रक्रिया द्रष्टव्या, सामान्येन वा द्रष्टव्या। प्रक्रिया वर्तते जक्षतुः इति। जघास जक्षतुः जक्षुः इत्यादीनि रूपाणि भवन्ति तत्र। जक्षतुः इति लिट्लकारे तत्र द्विवचनस्य रूपं भवति। एवं किल? अत्र अपि यः मूलधातुः भवति सः धातुः कः भवति? अद्भक्षणे इत्येव भवति। अद्भक्षणार्थपरकः एव धातुः अत्र स्वीक्रियते। एवं किल? अतः अदधातोः लिट् प्रत्ययः भवति अथवा लिट् लकारः भवति। तदनन्तरं लिट्यन्यदरस्याम् इत्यनेन सूत्रेण अस्य अद् इति धातोः स्थाने घस्लादेशः क्रियते विकल्पेन। एवं वा न वा? घस्लादेशपक्षे रूपं भवति किं? जक्षतुः इति। लिटः स्थाने कः आदेशः भवति? अत्र प्रथमपुरुषस्य द्विवचने अतुस् इति। तदेव उक्तवान् अग्रे घसेर्लिटि अतुस्। अतः का स्थितिः जायते? घस् अतुस्। तदनन्तरं कथयति द्वित्वं नाम धातोः द्वित्वं भवति। घस् घस् अतुस् समीचीनं। तदनन्तरं हलादिशेषः
अभ्यासस्य आदिहल् शिष्यते, अन्ये हलो लुप्यन्ते। अभ्यासः कः? द्वित्वानन्तरं प्रथमः यः भवति सः अभ्याससंज्ञकः भवति। नाम द्वित्वसमुदाये यः प्रथमः भवति सः अभ्याससंज्ञकः भवति। अतः तत्र आदिः एव हल् घ शिष्यते, अन्ये हलः यदि तस्मिन् अभ्यासे सन्ति ते लुप्यन्ते। सः अन्यः कः? सकारः, तस्य लोपः भवति। स्वरस्तु तथैव तिष्ठति, अतः घ इति लभ्यते। घस् अतुस् इति स्थितिः जाता। ततः कथयति कुहोश्चुः इति झकारः, नाम कुहोश्चुः इत्यनेन घकारस्य कः? झकारः। घस् अतुस्, समीचीनं। ततः कथयति अभ्यासे चर्च इत्यनेन जष्टुं, नाम जष्ट्वेन अस्य झकारस्य स्थाने जकारः आगच्छति इत्यर्थः। घस् अतुस्, एवं किल? घस् अतुस् इत्यवस्थायां तत्र सूत्रं भवति। गमहनजनखनघनघसां लोपः ङित्यनङि इत्यादि सूत्रेण तत्र कथयति गमहन इति उपधालोपः, नाम घस् अतुस् इत्यवस्थायां घस् इत्यस्य यः उपधावर्णः वर्तते तस्य लोपः क्रियते, एवं किल? अत्र च गमहनजनखनघसाम् इत्यस्य इत्यादि सूत्रस्य किञ्चित्, नाम तत्र निमित्तं किं भवति इति तत्र सूत्रार्थस्य किञ्चित् संक्षेपेणैव चर्चायाः अपेक्षा वर्तते अथवा ज्ञानस्य अपेक्षा वर्तते। किं कथयति तत् सूत्रमिति चेत् गमहनजनघनघस इत्येतेषाम् अङ्गानाम् उपधायाः लोपः भवति अजादौ प्रत्यये ङिति अनङि परतः, एवं किल? नाम अजादिः प्रत्ययः स्यात् स च ङित् स्यात् इति। अत्र अतुस् इति प्रत्ययः अजादिः वर्तते, यः तसः स्थाने कृतः वर्तते, तस्य ङित्वमपि वर्तते। कुतः? सार्वधातुकमपि अपि सार्वधातुकं ङित्वत् स्यात्, अथवा असंयोगाल् लिट्कित्। सत्यं, सार्वधातुकत्वं तु न भवति एव, यतः लिटः आर्धधातुकत्वमेव भवति। असंयोगाल् लिट्कित् इत्यनेन तत्र घस् इत्यस्मात् परतः यः लिट् अस्ति तस्य किद्वत् भावः आरोप्यते। सत्यं, सार्वधातुकम् इति न, सार्वधातुकमपि इति नास्ति, असंयोगाल् लिट्कित् इत्यनेन तस्य कित्वम् आरोप्यते। एवं तर्हि कित्वात् तत्र, नाम कित् परतः तत्र गमहनजनखनघसाम् इत्यादिना सूत्रेण घस् इत्यत्र उपधालोपः क्रियते। समीचीनं। का स्थितिः आसीत्? घस् अतुस्। अधुना का स्थितिः लब्धा? घस् अतुस्, नाम घकारोत्तरवर्ती अकारः लुप्तः इत्यर्थः। समीचीनं। घस् अतुस् इत्यवस्थायां खरिच इत्यनेन चर्त्वं क्रियते। खरिच इत्यनेन किं कथ्यते? खरिपरे झलान् च्यरः स्युः। खरपरतः कः? परतः खर् कः वर्तते? घस् इत्यत्र सकारः खरवर्णः वर्तते, अतः ततः पूर्वं झलवर्णः कः वर्तते? घकारः, तस्य चर्त्वं भवतु इत्युच्यते। चर्त्वात् तत्र तस्य स्थाने ककारः लभ्यते। कस्य स्थाने? घकारस्य स्थाने। अतः किं, का स्थितिः जाता अधुना? स अतुस्। तदनन्तरम् एकं सूत्रं शासिवसिकसीनां च इत्यनेन सूत्रेण तत्र अत्र विद्यमानः यः सकारः वर्तते तस्य षत्वं विधीयते। का स्थितिः जायते? श अतुस् मेलनेन कष संयोगे क्ष इति भवति। जक्षतुस् सस्य ऋत्वविसर्गे सति जक्षतुः इति रूपं सिद्ध्यति। समीचीनम्। अग्रे किं कथयति तत् पश्यन्तु। नाम मुख्यविचारः तु अधुना आरभ्यते। एतावता तु प्रक्रिया आसीत्, एतावता तु जक्षतुः इत्यस्य रूपसिद्धिः दृष्टा, तावदेव। मुख्यः विचारः तु अधुना अत्र कर्तव्यः। कः मुख्यः विचारः इति चेत् तत्र उच्यते अत्र चर्त्वे कार्ये, नाम अत्र चर्त्वे कार्ये अर्थात् चर्त्वे कर्तव्ये
उपधालोपो न स्थानिवत् इति। उपधालोपः केन कृतः? गमः न जनघनघसाम् इत्यनेन कृतः। एवं खलु परनिमित्तः अजादेशः। परनिमित्तः कः? परतः निमित्तं किं वर्तते? कित् यः वर्तते अतुस् सः। एवं किल? अजादेशः नाम तत्र घस् इति उपधावर्णः यः वर्तते अकारः, तस्य स्थाने लोप इत्याख्यः आदेशः स्थानिवत् स्यात् नाम अवत् स्यात्। यदि एवं स्यात् नाम अचः परस्मिन् पूर्वविधौ इत्यस्य प्रवृत्तिः यदि स्यात् तर्हि पूर्वत्वेन दृष्टः यः विधिः सः न स्यात्। कः विधिः सः? खरिच। चर्त्वं न स्यात्। कुतः? यतः खरिच इत्यस्य कृते परतः खरवर्णः न लभ्येत, अपि तु मध्ये अकारेण व्यवधानं स्यात्। तच्च व्यवधानं यथा न स्यात् तदर्थं तत्र चरविधौ तत्र अचः परस्मिन् पूर्वविधौ इत्यनेन प्राप्तः यः स्थानिवद्भावः तस्य निषेधः वक्तव्यः। एवं वा न वा? अतः परनिमित्तः अजादेशः स्थानिवन्न भवति चरविधौ। तच्च केन साधितं? न पदान्तो द्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर् विधिषु इत्यनेन सूत्रेण तत्र चरविधौ अत्र स्थानिवद्भावस्य निषेधः कृतः। अतः अत्र इदानीम् अस्मात् तत्र घकारात् परतः खरवर्णः अस्ति एव सकारः, अतः खरिच इत्यस्य अत्र प्रवर्तनं भवत्येव। अतः जक्षतुः इति रूपं सिद्ध्यत्येव इत्यर्थः। समीचीनम्। इति एतावता तत्र नपदान्त इति सूत्रस्य सर्वेऽपि विधयः अस्माभिः दृष्टाः। सर्वेषु अपि विधिषु एतेषु दशसु विधिषु तत्र अचः परस्मिन् पूर्वविधिः इत्यस्य सूत्रस्य प्रवृत्तिः भवत्येव नाम प्राप्तिः भवत्येव, परन्तु एषु दशसु स्थानेषु तस्य प्राप्तिः अथवा तस्य प्रवृत्तिः नापेक्षिता। कुतः? अनिष्टानि रूपाणि भवन्ति इति कृत्वा। अतः एषु दशसु स्थानेषु विशिष्य तत्र निषेधः सूत्रकारेण उक्तः। इतः पूर्वं तु एते दशविधयः यत्र नान्तर्भवन्ति तत्र तु परनिमित्तः अजादेशः स्थानिवद्भावं प्राप्नोत्येव। तत्स्थानं कुत्र दृष्टमस्माभिः? वव्रश्च इत्यत्र परनिमित्तः अजादेशः स्थानिवद् अपेक्षितः एव। एवञ्च गणयति इत्यत्रापि खलु दृष्टम्। अतः परनिमित्तः अजादेशः स्थानिवद् भवतु इति तु सामान्येन उक्तं, परन्तु परनिमित्तः अजादेशः स्थानिवद् भवतु इति वचनं येषु दशसु विधिषु अपि प्राप्यमाणम् आसीत् यच्च नापेक्षितम्। अतः अत्र निषेधः कृतः। भोः अचः परस्मिन् पूर्वविधौ महोदय भवान् अत्र प्रवृत्तिं मा करोतु, इतः अन्यत्र भवतः यत्रापि इच्छा अस्ति अथवा यत्र भवतः अनुकूलं स्थलं लभ्यते वव्रश्च इत्यादिषु तत्र भवतः प्रवृत्तिः भवतु, अत्र तु प्रवृत्तिः मा भवतु, अत्र भवतः अस्माभिः निषेधः क्रियते इति। समीचीनम्। एवञ्च अत्र इमानि दश उदाहरणानि आदाय यः विचारः अस्माभिः कृतः एषु दशसु विधिषु तस्य नितान्तम् अग्रे आगम्यमानस्य तत्र विषयस्य पठनाय सौकर्यम् अस्माभिः अनुभविष्यते। अग्रे अग्रे यथा यथा एते विषयाः मूले उपस्थिताः भविष्यन्ति तथा तथा तत्र पठितमासीत् खलु इति तत्र इतोपि एते विषयाः दार्ढ्यं प्राप्स्यन्ति। सद्यः यदि पुनः पुनः श्रुत्वा पुनः पुनः चिन्तनं कृत्वापि केचन संशयाः भवताम् अवशिष्टाः स्युः तर्हि मूले एते विचाराः पुनरपि अग्रे आगमिष्यन्ति। तत्र एतेषां स्पष्टता इतोपि दार्ढ्येन भविष्यति यदा तत्र एतेषाम् अनुवर्तनं जातं भविष्यति। अतः तथापि यावच्छक्यम् अत्रैव अवगमनाय प्रयासः कर्तव्यः, येन अग्रे अपि विषयः सरलतया एव स्पष्टः स्यात्, भ्रमाय न स्यात् इति कृत्वा। समीचीनम्। अस्तु, ततः अग्रे कथयति। किं कथयति?
तद्द्रष्टव्यम्। भाष्ये तु पूर्वत्रासिद्धेन स्थानिवत् इति अवष्टभ्य, पूर्वत्रासिद्धेन स्थानिवत् इति अवष्टभ्य द्विर्वचन सवर्णानुस्वारदीर्घजश्चरः प्रत्याख्याताः इति। एवं किल। नाम भाष्ये एकं वार्तिकम् अथवा एकः सिद्धान्तः उक्तः। कः सिद्धान्तः? तत्र पूर्वत्रासिद्धेन स्थानिवत्, नाम पूर्वत्रासिद्धकाण्डे असिद्धकाण्डम् उच्यते। तत् किं? त्रिपादी इत्यस्य अन्यदपि नाम किं वर्तते? असिद्धकाण्डं। सपादसप्ताध्याय्याः अपरं नाम किं वर्तते? सिद्धकाण्डम् इति। अथवा पूर्वत्रासिद्धकाण्डम् अथवा पूर्वत्रासिद्धक्षेत्रं किं वर्तते? त्रिपादी। एवं वा न वा? सः असिद्धकाण्डः वर्तते। अतः यथा रामायणे भिन्नभिन्नकाण्डत्वेन तत्र वर्गीकरणं कृतं भवति खलु, एवम् अस्माकं पाणिन्यष्टकस्यापि द्विधा विभागः वर्तते, सिद्धकाण्डम् असिद्धकाण्डञ्च। एवं किल। अतः असिद्धकाण्डे तत्र स्थानिवद्भावो न भवति इति भाष्यकारेण कयाचित् युक्त्या तत्र भाष्ये प्रतिपादितं वर्तते। तर्हि सिद्धकाण्डे स्थानिवद्भावः न भवति इति अवष्टभ्य इत्यस्य कः अर्थः? इति प्रारभ्य इति, नाम एतस्य आरम्भं कृत्वा इत्यर्थः। नाम पूर्वत्रासिद्धे नाम असिद्धकाण्डे स्थानिवद्भावः एव न भवति। नाम असिद्धकाण्डसम्बद्धः यदि कश्चन विधिः क्वचित् कर्तव्यः तर्हि तत्र स्थानिवद्भावः एव न भवति इति तत्र आरम्भः कृतः क्व? भाष्ये। अतः तेन तत्र अस्मिन् सूत्रे द्विर्वचनविधेः, सवर्णविधेः, अनुस्वारविधेः, दीर्घविधेः, चर्विधेः च निषेधस्य अपेक्षा एव नास्ति। एतान् विधीन् विहाय ये अन्ये विधयः वर्तन्ते। कति जाताः इति? द्विर्वचनविधिः, सवर्णविधिः, अनुस्वारविधिः, दीर्घविधिः, जश्विधिः, चर्विधिः च षड्विधयः ये सन्ति। एतेभ्यः अतिरिक्ताः ये चत्वारः विधयः वर्तन्ते ते एव विधयः अत्र परिगणनीयाः इति। नाम एतेषां षण्णां विधीनाम् अपेक्षा नास्ति। कुतः? यतः तत्र भाष्यकारेण युक्त्या इदं सिद्धान्तितं यत् पूर्वत्रासिद्धे नाम असिद्धकाण्डे नाम त्रिपादिसम्बद्धे विधौ कर्तव्ये स्थानिवद्भावो न भवति इति। तर्हि भवन्तः पश्यन्तु अत्र द्विर्वचनविधिम्, अत्र षड्विधयः ये परिगणिताः ते षडपि विधयः किं तत्र असिद्धकाण्डे अन्तर्भवन्ति वा इति चेत् तत्र द्विर्वचनविधिः केन क्रियमाणः आसीत्? अनचि च इति चेत् अष्टमाध्यायस्य चतुर्थपादस्य 47 सूत्रं भवति। नाम त्रिपाद्यामेव अस्ति, स्पष्टं भवति। अतः असिद्धकाण्डे एव अस्ति, नाम पूर्वत्रासिद्धाधिकारे एव अस्ति। अतः पूर्वत्रासिद्धे तत्र द्विर्वचनकर्तव्ये स्थानिवद्भावः न भवति इति भाष्यकारेण उक्तम्। एवमेव सवर्णविधिः, परसवर्णविधिः कृतः खलु अस्माभिः केन? अनुस्वारस्य यै परसवर्णः इति खलु। तत् क्व वर्तते इति चेत् तदपि असिद्धकाण्डे एव वर्तते। कथम्? अष्टमाध्यायस्य चतुर्थपादस्य 58 सूत्रं भवति, अर्थात् त्रिपाद्यामेव वर्तते तत्। एवमेव एतत् पश्यन्तु किम् अनुस्वारविधिः वर्तते। न अनुस्वारात् पूर्वं कः? सवर्णविधिः वर्तते, सत्यम्। अनुस्वारविधिः कः वर्तते? अनुस्वारस्य यै परसवर्णः, सत्यं, तत्तु उक्तमेव। सवर्णविषये कः विधिः अस्माभिः दृष्टः? नश्चापदान्तस्य झलि। नैव, सवर्णविधिः तु अनुस्वारविधिः एव वर्तते, सत्यं सत्यं। नैव, अहमेव भ्रान्तः वा इति। द्विर्वचनविषये अनचि च दृष्टः खलु। आम्, सवर्णविषये कः विधिः दृष्टः? परसवर्णत्वं केन कृतम्? अनुस्वारस्य यै परसवर्णः इत्येन कृतं खलु। तच्च त्रिपाद्याम् अस्ति इति अधुनैव अस्माभिः ज्ञातम्। आम्, अनुस्वारविधौ अस्ति नश्चापदान्तस्य झलि, समीचीनम्। तर्हि नश्चापदान्तस्य झलि इत्यपि यदि पश्यामः अष्टमाध्यायस्य तृतीयपादस्य 42 सूत्रं भवति। तर्हि इदमपि त्रिपादित्वेन व्यवह्रियते, नाम पूर्वत्रासिद्धे एव अस्यापि अन्तर्भावः भवति। एवं दीर्घविधानम् अस्माभिः तत्र पठितं केन? हलिच इत्यनेन। क्व? किम् उदाहरणं स्वीकृतमासीत्? प्रतिदीव्ना, तत्र हलिच इत्यनेन दीर्घः कृतः खलु। अतः
हलि च इत्यपि यदि पश्यामः तदपि त्रिपाद्यामेव भवति। कुतः? तत्र अष्टमाध्यायस्य द्वितीयपादस्य सप्तसप्ततितमं सूत्रं भवति। अष्टमाध्यायस्य द्वितीयपादस्य एव आरम्भात् तत्र त्रिपादी आरब्धः भवति, अतः इदमपि असिद्धकाण्डे एव अस्ति। तदनन्तरं चरविधौ तु अस्माभिः अधुनैव उदाहरणं दृष्टं तत्र। केन चर्त्वं क्रियते? खरिच इत्यनेन क्रियते। खरिच इति क्व वर्तते इति चेत् खरिच इत्यपि त्रिपाद्यामेव वर्तते। तत्र अष्टमाध्यायस्य चतुर्थपादस्य पञ्चपञ्चाशं सूत्रं भवति खरिच इति सूत्रं। समीचीनम्। अतः एते ये विधयः वर्तन्ते, एते सर्वेपि ये विधयः वर्तन्ते, ते विधयः तत्र त्रिपाद्याम् अन्तर्भवन्ति, अथवा पूर्वत्र सिद्ध्याधिकारे अथवा असिद्धकाण्डे अन्तर्भवन्ति इति कृत्वा एतेषां तत्र एतत् सम्बद्धविधिषु तत्र स्थानिवद्भावः न भवति इति भाष्यकारेण आरम्भः कृतः वर्तते। अतः भाष्यकारेण अपि तत्र कयाचित् युक्त्या एव तद् वचनम् उक्तं वर्तते। किं वचनं नाम पूर्वत्रासिद्धेन स्थानिवत् इति वचनम् उक्तं वर्तते। अतः तत्र पूर्वत्रासिद्धेन स्थानिवत् इति वचनेन तत्र एतेषां तत्र निवृत्तिः साधिता वर्तते। एवं खलु? भाष्यकारेण अत्र स्थानिवद्भावस्य निवृत्तिः पूर्वत्रासिद्धेन स्थानिवत् इत्यनेन वचनेन एव साधिता वर्तते। अतः अस्मिन् सूत्रे नाम नपदान्त इत्यस्मिन् सूत्रे एते षड्विधयः न परिगणनीयाः इति तत्र उच्यते। एवं किल? एते षड्विधयः तत्र नैव परिगणनीयाः। समीचीनम् इति अस्याः पङ्क्तेः भवति अभिप्रायः अथवा स्वारस्यं। किमुक्तं? का पङ्क्तिः? तदेव भाष्ये तु पूर्वत्रासिद्धे न स्थानिवत् इति अवष्टभ्य द्विर्वचनस्वर्णानुसारदीर्घचश्चरः प्रत्याख्याताः। नाम एतेषामत्र अपेक्षा नास्ति, एतेषामत्र प्रत्याख्यानमेव कर्तव्यम् इत्यर्थः। समीचीनम्। अग्रे किं कथयन्नस्ति इदानीं तदस्ति द्रष्टव्यम्। पश्यन्तु, अग्रे कथयति किञ्च दीर्घादाचार्याणाम् इत्युत्तरं। ततः अपि पूर्वमत्र एकः विषयः मया वक्तुम् इष्यते। यदि मोतिलाल् बनारसीदास् इति टीका भवतां सविधे अस्ति तर्हि तस्य मोतिलाल् बनारसीदास् इत्यत्रत्यं प्रकाशनं यदि भवतां हस्ते अस्ति तर्हि अत्र किञ्च इत्यत्र एकं फुट् नोट् दत्तम् अस्ति। पश्यन्तु, अवधानेन पश्यन्तु। अर्थात् पादटिप्पणी दत्ता वर्तते, उपरि एकमिति लिखितं वर्तते किञ्च। ततः अग्रे अधः पादटिप्पणीं पश्यन्तु, किं लिखितमस्ति? अयं पङ्क्तिसप्तकपाठः, नाम इतः अग्रे 6-7 पङ्क्तयः ये पठिताः वर्तन्ते अग्रे, सः पाठः प्रौढमनोरमा व्याख्याने तु शब्दरत्नः इत्यतः प्राक् स्थितः। नाम पूर्वं प्रौढमनोरमा व्याख्याने तु शब्दरत्ने इति कुत्र उक्तम् इति चेत् पूर्वं गच्छन्तु, एकपृष्ठं पूर्वं गच्छन्तु। यदि बनारसीदास् प्रकाशनम् अस्ति, नास्ति चेदपि तत्र सवर्णविधौ अस्माभिः तत्र वस्तुतस्तु सवर्णविधौ इदम् उदाहरणं न भवति इत्यत्र अन्तिमपङ्क्तित्रयं पश्यन्तु। तत्र उक्तं किम् उक्तं पश्यन्तु। प्रौढमनोरमा व्याख्याने तु शब्दरत्ने पादमाचष्टे पादयति ततः क्विप् पाद् हसति इत्यादौ झयोः अन्यत्रस्याम् इति पूर्वसवर्णे कर्तव्ये पूर्वस्मात् परस्य विधिरिति पञ्चमी समासप्राप्तस्थानिवद्भावनिषेधार्थमिह सूत्रे सवर्णग्रहणमिति प्रपञ्चितम् इत्युक्तं खलु। तत्र अस्ति किम्? अस्याः पङ्क्तेः आरम्भे वर्तते किं? प्रौढमनोरमा व्याख्याने तु शब्दरत्ने इति खलु। तत्स्थानं ज्ञातम्। इदानीमत्र पादटिप्पणीं प्रति आगच्छन्तु। अत्र किमुक्तम्? अयं पङ्क्तिसप्तकपाठः प्रौढमनोरमा व्याख्याने तु शब्दरत्नः इत्यतः प्राक् स्थितः। वस्तुतः इदानीम् अग्रे अस्माभिः
इतः आरभ्य कुतः आरभ्य किञ्च दीर्घादाचार्याणाम् इत्यतः आरभ्य अन्ते किं नाम अस्य पेहरा समाप्ति यावत् सवर्णविधौ षिण्ढी इति नोदाहरणमित्यास्तां तावत् एतावत् पर्यन्तः यः पाठः वर्तते सः पाठः वस्तुतः तत्र पूर्वं सवर्णविधौ अन्ते यदुक्तं प्रौढमनोरमाव्याख्याने तु शब्दरत्ने ततः पूर्वम् अयं पाठः अस्ति इति अस्माभिः ज्ञातव्यम् इति एषः सम्पादकः कथयति। नाम ततः पूर्वम् अयं पाठः स्थितः वर्तते। परन्तु अत्र तर्हि अनन्तरं कुतः अयं पाठः लिखितः अभूत् इति चेत् लेखकप्रमादादिना इहागतः इति प्रतिभाति। नाम लेखकाः ये सन्ति केचन उत्तरवर्तिनः लेखकाः पाठस्य सम्पादकाः तेषां प्रमादेन पूर्वं कथनीयः एषः पाठः इदानीम् अत्र आगतः वर्तते अथवा कदाचित् मूललेखकस्यापि अयं प्रमादः भवितुम् अर्हति। अतः कथयति किं कपुस्तकपाठम् अनुसृत्य तु कथञ्चित् इहापि समर्थनीयः। नाम तत्र बालमनोरमायाः व्याख्याने अयं पाठः क्वचित् मूलमातृकासु अत्र अनन्तरमपि दृश्यमानः वर्तते, क्वचित् पूर्वमपि दृश्यमानः वर्तते। परन्तु यदि अनन्तरं दृश्यमानः वर्तते क्वचित् मातृकायाम् अयं पाठः तर्हि तु अनन्तरत्वेनपि अस्य तत्र समर्थनम् अथवा प्रतिपादनम् अस्माभिः कर्तव्यम्। अन्यथा अस्य सम्बन्धः तु आधिक्येन तत्रैव भाति। क्व प्रौढमनोरमा व्याख्याने तु शब्दरत्ने इत्यादि पङ्क्तिः आरब्धा, तस्याः पङ्क्तेः प्रागेव अस्य एतासां पङ्क्तीनामपि तत्र व्याख्यानं युज्यते इत्यर्थः। एवं खलु। अतः अस्तु, तत्र वा पाठः स्यात् अत्र वा पाठः स्यात्, अस्माभिः तु पङ्क्तीनां समन्वयनं कर्तव्यमेव। सर्वं च पठित्वा स्पष्टता अपि भविष्यति अस्माकं यत् तत्र अस्य पाठः कर्तव्यः वा अथवा अत्रैव युज्यते वा इति। अस्तु, विचारः कः? सः विचारः श्रोतव्यः। किञ्च दीर्घादाचार्याणाम् इत्युत्तरं नाम एतस्मात् अनन्तरं अनुस्वारस्य यैपरसवर्णः वापदान्तस्य तोर्लि उदस्थास्तम्भोः पूर्वस्य झयोः षष्ठोटि इति षट्सूत्रीपाठोत्तरं नाम एतानि षट्सूत्राणि पठितानि तदनन्तरं झलां जष्झषि अभ्यासे चर्चा खरिच वावसाने अणोप्रगृह्यस्यानुनासिकः इति पञ्चसूत्रीपाठः इति हलोयमाञ्यमिलोपः इति सूत्रभाष्यसम्मतः सूत्रक्रमः। नाम सूत्रभाष्ये एवं रीत्या सूत्रक्रमः उक्तः वर्तते। अद्यतनसूत्रपाठक्रमः यः वर्तते सः कथं वर्तते तद् भवन्तः पश्यन्तु। भवतां पुरतः यदि अष्टाध्यायी अस्ति तर्हि अष्टाध्यायीम् उद्घाट्य पश्यन्तु। तत्र दीर्घादाचार्याणाम् एतदनन्तरं किं सूत्रं वर्तते? झलां जष्झषि। अत्र किं कथयति? अनुस्वारस्य यै परसवर्णः। तदनन्तरम् अद्यतनसूत्रपाठस्य सूत्राणां क्रमम् एकवारं सर्वमपि अहं पठामि। उभयत्र भवन्तः दृष्टिं कुर्वन्तु कुत्र भेदः वर्तते कुत्र न। भवतां पुरतः अष्टाध्यायी अपि वर्तते, महाभाष्यकारेण यः पाठः अनुमन्यते अष्टाध्याय्याः तदपि व्याख्यात्र अत्र उक्तः एव वर्तते। भेदः कः इति पश्यन्तु। दीर्घादाचार्याणाम् इत्यतः अष्टाध्याय्याः पाठं पश्यन्तु। किमुक्तं? दीर्घादाचार्याणां झलां जष्झषि अभ्यासे चर्चा खरिच वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य यै परसवर्णः वापदान्तस्य तोर्लि उदस्थास्तम्भोः पूर्वस्य झयोः षष्ठोटि हलोयमाञ्यमिलोपः झरोझरिसवर्णे। एवं रीत्या पाठः वर्तते। अत्र कः पाठः वर्तते? नाम भाष्यकाररीत्या कः पाठः वर्तते? तत्र पाठः वर्तते दीर्घादाचार्याणाम् एतदनन्तरम् अनुस्वारस्य यै परसवर्णः इति पाठः साक्षात् वर्तते। एवं खलु। तदनन्तरं वापदान्तस्य इति, तदनन्तरं तोर्लि, तदनन्तरम् उदस्थास्तम्भोः पूर्वस्य, तदनन्तरं झयोः तदनन्तरं षष्ठोटि एवं रीत्या पाठक्रमः वर्तते। तदनन्तरं भाष्यकारः झलां जष्झषि यच्च आधुनिकपाठेषु दीर्घादाचार्याणाम् एतदनन्तरं दृश्यते। किं? झलां जष्झषि। सः तदनन्तरं झलां जष्झषि अभ्यासे चर्चा खरिच वावसाने अणोप्रगृह्यस्यानुनासिकः इति पञ्चसूत्राणि यानि वर्तन्ते तानि सूत्राणि सः षष्ठोटि इति सूत्रानन्तरं
मनुते कः भाष्यकारः नाम तत्समये पाठः एवम् आसीत् इत्यर्थः। तर्हि एवं रीत्या भाष्यकाररीत्या यदि पाठं स्वीकुर्मः वयम् एवं किल, तर्हि किं नाम भाष्यकाररीत्या यदि पाठः स्वीकृतः तर्हि किं स्यात्, तर्हि तत्र कथयति एवञ्च षण्ढी इत्यत्र नपरसवर्णप्रसक्तिः इति। षण्ढी न शिण्ढी, नाम शिण्ढी इत्यत्र परसवर्णस्य प्रसक्तिरेव न भविष्यति इति कथयति। कुतः कथयति परसवर्णे कर्तव्ये षकारस्थानिकस्य जस्त्वस्य असिद्धत्वेन, एवं खलु, पूर्वं प्रति परशास्त्रस्य असिद्धं, त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वम्, एवं खलु। अतः किमुक्तं परसवर्णे कर्तव्ये षकारस्थानिकस्य, नाम परसवर्णविधायकं शास्त्रं, तर्हि तत्र पूर्वं भवति खलु किम् अनुस्वारस्य यै परसवर्णः इति। जष्टुशास्त्रं तु अनन्तरं भवति खलु, वा न वा, झलां झषि इति। अतः षकारस्थानिकस्य जष्ट्वस्य असिद्धत्वेन, नाम जष्टुं यद् वर्तते तद् असिद्धं भवति। षकारस्य खलु तत्र कः डकारः क्रियते, अतः सः तु असिद्धः, ययपरकत्वं न लभ्यते, ययपरकत्वाभावात् इति। सर्वथापि सवर्णविधौ शिण्ढीति नोदाहरणम् इत्यास्तान् तावत्। नाम शिण्ढीति उदाहरणं न भवत्येव इति, नाम सवर्णविधौ शिण्ढीति उदाहरणं न स्वीकर्तुं शक्यते एव इत्यर्थः, एवं किल। अतः तत्र शिण्ढिः इति उदाहरणं सर्वथापि न भवति इति। अस्य तर्हि अस्य विचारस्य सम्बन्धः क्व वर्तते इति चेत् पूर्वं यः विचारः कृतः तत्रैव सम्बन्धः वर्तते। क्व यत् सा पङ्क्तिः या अस्माभिः दृष्टा, या च पादटिप्पणीकर्त्रा अस्माकं कृते निर्दिष्टं किं प्रौढमनोरमाव्याख्याने तु शब्दरत्ने, यतः शिण्ढीशब्दविचारे तु तत्र प्राधान्येन विचारः प्रचलति शिण्ढीशब्दमादाय। अतः शिण्ढीशब्दस्य तत्रैव अन्तर्भावः कर्तव्यः इत्यर्थः, एवं किल। अतः एवं रीत्या तत्र विशिष्टा काचित् व्यवस्था अस्माभिः द्रष्टव्या भवति। नाम अष्टाध्याय्याः अपि एवं रीत्या पाठभेदाः सन्ति। क्वचित् सूत्राणि अग्रे दृश्यन्ते, क्वचित् पूर्वं दृश्यन्ते। भाष्यकारमतेन तु एवमपि सूत्रपाठः दृश्यते, पश्चात् तत्र सूत्रपाठेषु किञ्चित् भेदः अपि जातः दृश्यते इत्यर्थः। इत्यपि विचारः शिण्ढीसम्बद्धः एव। अतः अत्र भवन्तः पश्यन्तु, नाम भाष्यकाररीत्या पादस्य अन्ते, नाम अष्टमाध्यायस्य चतुर्थे पादे अयं प्रसङ्गः वर्तते। दीर्घहदाचार्याणामिति 250 सूत्रं किमपि वर्तते। तदनन्तरं पाठभेदः दृश्यते। अतः पाठभेदे सति शिण्ढी इत्यादि प्रयोगेषु सवर्णविधौ शिण्ढी इति उदाहरणं न भवति। नाम सवर्णविधौ स्थानिवद्भावस्य निषेधस्य उदाहरणं तन्न भवति। अतः तत्तु उदाहरणं न युज्यते इति पुनरपि प्रौढमनोरमाकारेण यः अथवा दीक्षितेन यः शिण्ढी इति उदाहरणं दत्तं तस्य खण्डनम् अत्र एतया रीत्यापि कृतम् अभूत् इत्यर्थः। भवतु अत्र अधिकजिज्ञासा यै तावत् तत्र हलोऽयमाम्यमिलोपः इति सूत्रस्थं भाष्यं द्रष्टव्यं। तस्मिन् भाष्ये सूत्रक्रमः एवम् उक्तः वर्तते इति अधुना उक्तमेव। समीचीनं भवतु। इदानीं वयम् अस्माकं यः विचारः प्रवर्तते, यदेकं रूपमादाय अस्माभिः महती काचित् शास्त्रीया व्यवस्था श्रुता अवगता च, तद्रूपं प्रति एव पुनः वयम् आगच्छन्तः स्मः। कथयति, किं कथयति इति स्थानीति, मूले उक्तं पश्यन्तु। इति स्थानिवद्भावनिषेधः, नाम क्व सुधय उपास्यः इत्यत्र, एवं खलु। सर्वादौ पश्यन्तु। इदानीम् एकवारं यात्रायाः आवृत्तिं कुर्वन्तु, चिन्तयन्तु अस्माभिः कथं कथं यात्रा कृता। स्थानिवदादेशः इति उक्तं। ई स्थाने यः आदेशः सः स्थानिवद् भवति। तथा चेत्
अनचि च इति द्वित्वं न स्यात्। कुतः? यतः य इति अवत् लब्धः, परन्तु तत्रैव उक्तं किम्? अनल्विधौ नाम अल्विधौ न। अतः अत्र अल्विधौ स्थानिवद्भावो न भवति। अतः अत्र किं कर्तव्यं तर्हि? सत्यम्, अल्विधौ स्थानिवद्भावः न भवति, तर्हि द्वित्वं प्राप्तं, परन्तु पुनरपि अग्रिमे घट्टे अल्विधौ अपि स्थानिवद्भावः प्राप्तः। केन? अचः परस्मिन् पूर्वविधौ किमुच्यते? परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति। अतः अत्रापि तर्हि परनिमित्तः नाम उपास्य इत्यत्र उकारनिमित्तः, अजादेशः नाम अचः स्थाने विहितः यः आदेशः य इति स्थानिवत् स्यात् नाम ईवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये नाम द्वित्वे कर्तव्ये। पूर्वत्वेन कः विधिः दृश्यमानः वर्तते? द्वित्वविधिः दृश्यमानः वर्तते। एवं खलु? प्राप्तः, परन्तु नपदान्तद्विर्वचन, तत्र द्विर्वचनं नाम द्वित्वविधिः नाम द्वित्वविधौ कर्तव्ये, तत्र परनिमित्तः अजादेशः स्थानिवन्न भवति इति स्थानिवद्भावनिषेधः। नाम स्थानिवद्भावः यः अत्र प्राप्तः तस्य निषेधः इत्यर्थः। तदेव कथयति व्याख्याता। किं कथयति? एव अनेन सूत्रेण, केन सूत्रेण? नपदान्त इत्यनेन सूत्रेण सूधय इत्यत्र द्वित्वनिषेधे कर्तव्ये यकारस्य स्थानिवत्वनिषेधः इत्यर्थः। नाम स्थानिवद्भावं न प्राप्नोति इत्यर्थः इति चर्चितमेव अस्माभिः। एवं किल? एवञ्च अग्रे कथयति अच्परकत्वाभावेन, नाम इदानीम् अच्परकत्वं न लभ्यते। कस्य? यरः परतः अच् न लभ्यते। एवं खलु? स्मरन्तु अनचि च इत्यस्य अर्थं। कः अर्थः? नाम अचः परस्य यरोद्वेवास्तः न तु अचि इति खलु उक्तम्। अतः अत्र अचपरकत्वमेव न लभ्यते। कुतः? स्थानिवद्भावः न भवति इत्यतः। अनचि च इति निषेधाभावात्, नाम अनचि च इत्यस्य निषेधस्य अभावः, नाम तस्य निषेधः अत्र, नाम अनचि च इति यः निषेधः उक्तः तस्य निषेधस्य अभावः अत्र वर्तते। नाम अचि न इति यः निषेधः अनचि च इत्यनेन सूत्रेण एव उक्तः, सः निषेधः अत्र न प्रवर्तते। नाम अत्र परतः अच् एव न लभ्यते इति। अतः द्वित्वं भवत्येव इति। अतः कथयति धकारस्य द्वित्वं निर्बाधम् इति भावः। नाम धकारस्य अत्र द्वित्वं भवत्येव इत्यर्थः। अतः अनचि च इत्यनेन द्वित्वं विधाय तत्र सु ध ध य इति स्थितं। नाम एषा स्थितिः अस्माकं सविधे लब्धा भवति। इतः अनन्तरम् अत्र अग्रिमाः क्रियाः आरब्धाः भविष्यन्ति, अग्रिमाः व्यवस्थाः अस्माभिः अत्र ज्ञाताः भविष्यन्ति। तेषाञ्च नाम लक्ष्यम् अस्ति सुध्युपास्यः इत्यत्र चतुर्णां रूपाणां सिद्धिः अस्माभिः कर्तव्या अस्ति। तत्र क्वचित् एकः धकारः भवति, क्वचित् धकारद्वयं भवति, क्वचित् तत्र एकः यकारः भवति, एकः अथवा द्वौ यकारौ भवतः। एवं रीत्या तत्र रूपसिद्धिः अस्माभिः करिष्यते। एवञ्च इतः अग्रिमा व्यवस्था अस्माभिः अग्रिमेषु पाठेषु ज्ञास्यते, पठिष्यते। इतः पूर्वं तावत् नपदान्त इति सूत्रस्य तु सम्पूर्णतया अस्माभिः कर्तव्यं वर्तते चिन्तनं। यतः तत्र अतिप्रौढाः विषयाः ये सद्यः व्याख्यायाम् आगताः, नाम प्रौढमनोरमाग्रन्थस्थाः विषयाः अथवा शब्दरत्नादिग्रन्थस्थाः विषयाः, तेषां यदि पूर्णतया जिज्ञासा यै अधुनैव भवतां तत्र अस्ति इच्छा नाम ज्ञातव्याः ते, तर्हि ते ग्रन्थाः अधुनैव उद्घाट्य भवद्भिः द्रष्टव्याः। अन्यथा सद्यः मूलस्य अथवा
तत्र व्याख्या या वर्तते नाम तत्तद्विधौ यद्यद् उदाहरणमत्र दत्तं तत्र नपदान्तित्यस्य सूत्रस्य प्रवृत्तिः कथम् इति यदि सद्यः तावद् नाम अस्मिन् विधौ इदम् उदाहरणं भवति अत्र नपदान्त इति सूत्रम् एवं कार्यं करोति इति एतावदपि यदि स्पष्टं तर्हि अग्रे विषयः भवतां सुकरः भविष्यति। एवञ्च अद्यतनपाठस्य अत्रैव उपसंहरणं क्रियते। अग्रिमपाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। सुद्विपास्यः इति प्रयोगसम्बद्धं विषयं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अत्सन्धिप्रकरणस्य एषः 15 पाठः समाप्तिं गतः।